ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ శ్రీమాత్రే నమ ఈరోజు అన్నపూర్ణ స్తోత్రం ఇది ఎంతో శుభప్రదమైంది అన్ని కార్యాలలో విజయం లభిస్తుంది అష్టైశ్వర్యాలను సిద్ధింపజేస్తుంది ఈ స్తోత్రాన్ని సదా పఠించడం లేదా వినడం వల్ల ఏ కొరత లేకుండా మనశ్శాంతితో జీవించగలమని పెద్దలు చెప్తున్నారు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు పెట్టాను వాటిని విని భగవంతుని కృపకు పాత్రలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ అన్నపూర్ణ స్తోత్రం నిత్యానందకరీ వరాభయకరీ సౌందర్యరత్నాకరీ నిర్ధూతాకి ఘోర పాపనికరీ प्रत्यक्षमाहेश्वरी माहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी नानारत्नविचित्रभूषणकरी हे माम्बराडम्बरी मुक्ताहारविडम्बमानविलसद्वक्षोज कुम्भान्तरी काश्मीरागरुवासिताङ्गरुचिरा काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी माता योगानन्दकरी रिपुक्षयकरी धर्मैकनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी सर्वैश्वर्यकरी तपःफलकरी काशीपुराधीश्वरी भिक्षान्दीः कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी कैलासाचलकन्दरालयकरी गौरी ह्युमाशाङ्करी कौमारी निगमार्थगोचरकरी हाङ्कार भीग्राक्षरी मोक्षद्वार कवाटपाटनकरी काशीपुराधीश्वरी भिक्षान्दिः कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी माता दृश्यादृश्यविभूतिपावनकरी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रखेलनकरी विज्ञानदीपाङ्कुरी श्रीविश्वेशमनः प्रमोदनकरी काशीपुराधीश्वरी भिक्षान्देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता, माता अन्नपूर्णेश्वरी आ दिक्षान्तसमस्तवर्णनिकरी शम्भुप्रिये शाङ्करी काश्मीरे त्रिपुरेश्वरी त्रिने विश्वेश्वरी श्रीधरी स्वर्गद्वारकवाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी उर्वी सर्वजयेश्वरी जयकरी माता, सर्व जय माता कृपासागरी नारी नारीनीलसमानकुन्तलधरी नित्यान्नदानेश्वरी साक्षान् मोक्षकरी सदाशुभकरी काशीपुराधीश्वरी भिक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी माता अन्न देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुन्दरी प्रियकरी, सौभाग्यमाहेश्वरी भक्ताभीष्टकरी सदाशुभकरी काशीपुराधीश्वरी भिक्षान्देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी माता चन्द्रार्कानलकोटिकोटिसदृशा चन्द्रांशुबिम्बाधरी चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी माला काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी क्षत्रत्राणकरी महाभयकरी माता कृपासागरी साक्षान्मोक्षकरी सदाशिवकरी विश्वेश्वरी श्रीधरी दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी माता अन्नपूर्णेश्वरी माता अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् इति श्रीनपूर्णा स्तोत्रं सम्पूर्णं यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते सर्वं श्रीशिवार्पणमस्तु